मंगल मुहूर्ते नमः। अयं मुहूर्त सुमुहूर्तोऽस्तु। देवीं वाचमजनयन्त देवास्तां विश्वरूपां पशवो वदन्ति स्थानमन्त्रेशमूर्जन्द्रुवाणाध्यमर्वागस्वामभिषश्चैतु यशिवो नामरूपाभ्यां या देवी सर्वमङ्गलं तयोः संस्मरणां तुंसा सर्वतो जयमङ्गलम्। लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवो येषामिन्दिवृश्यामोर्ध्यास्तो जनार्दनः आपदमुपहर्तारां धातारां सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। सुमुखच्चेकदन्तच्च कपिलो गजकर्णिका लम्बोदरच्च विकटो विघ्नराजगणाधिपः धूमकेतुर्गणाध्यक्षो पालचन्द्रो गजानन वक्रतुण्डशर्पकर्णो हैरम्बो स्कन्दपुरोजा षोडशैकनामानि यपटे शून्यदपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तदा संग्रामे सर्वकार्येषु विघ्नस्तन ध्यायते। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। अभिसिद्ध्यर्थसिद्ध्यर्थं पूजितो यस्सर्वै सर्वविघ्नतच्चिदे तस्मै श्रीमहागणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते। लक्ष्मी नारायणाभ्य नमः। उमामहेश्वराभ्य नमः। वाणी हिरण्यगर्भाभ्य नमः। शशि पुरन्दराभ्य नमः। अरुन्धति वशिष्ठाभ्य नमः। श्री सीतारामाभ्य नमः। सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो भागवतेभ्यो नमः। आ చెమ్ములు కలకద్దుకోండి। ఆచమ్య ప్రాణాచమ్య కేశవాయ స్వహ నారాయణ 2000 పెట్టండి అంతే। కేశవాయ స్వహ నారాయణాయ స్వహ గోవిందాయ నమః విష్ణవే నమః మధుసూదనాయ నమః త్రివిక్రమాయ నమః వామనాయ నమః శ్రీధరాయ నమః ఋషికేశాయ నమః పద్మనాభాయ నమః దామోదరాయ నమః వాసుదేవాయ నమః సంకర్షణాయ నమః పురుషోత్తమాయ నమః ఆదోక్షాయ నమః నారసింహాయ నమః అచ్యుతాయ నమః జనార్దనాయ నమః ఉపేంద్రాయ నమః అరయే నమః। శుభాభిదయార్చంచ శుభే శోభనముహూర్తవాత్ బుద్ధ్యాం జంబుద్వీపే भरतवर्षे भरतखंडे मेरो दक्षिण दिग्भागे श्रीशैलस्य प्रदेशे कृष्णावेण्यां गोदावर्योर्मध्यदेशे समस्तदेवता ब्राह्मण हरिहर सन्निधौ व्यवहारिक चान्द्रमानेन प्रभवादि 6 संवत्सराणां मध्ये जय नाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपद मासे शुक्लपक्षे अदा चवितम्यां लक्ष्मीवासरे शुभयोगे शुभकरणे एवं गुण विशेषण विशिष्टयां शुभातीतौ अस्माकम् अनुकोंडि साकुटुंबानां क्षेमस्थैर्यविजय अभय आयुरारोग्याभिवृद्ध्यर्थं मम धर्मार्थकामोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्रीमान श्रीमतः पालकाय गोत्रोद्भवस्य पेरु श्रीनिवास नामधेयस्य धर्मपत्नी मेळ पेरु అయితే బాబు పేరు చెప్పు మొదలు కనకయ్య నామధేయस्य धर्मपत्नी అమ్మ పేరు చెప్పు గోపమ్మ నామధేయस्य అదసపుత్రాయాం శ్రీనివాస నామధేయस्य మేవట పేరు नी भार्य श्रीलता नामधेयस्य अंतेना सकुटुंब सपरिवार पत्रस्य गंगाधरी गोत्रोद्भवस्य मी अने पेरु वेंकटस्वामी नामधेयस्य धर्मपत्नी नी पेरु चेप्पु वेंकटम्म नामधेयस्य रघु नामधेयस्य सरिता नामधेयस्य वंशी नामधेयस्य प्रीति नामधेयस्य संदीप नामधेयस्य तिरुमला नामधेयस्य गोपीनाथ नामधेयस्य सकुटुंब सपरिवार पत्रस्य पालकाय गोत्रोद्भवस्य जपु मेन पेरु मत्स्य नामधेयस्य धर्मपत्नी नी पेरु वेंकटम्म नामधेयस्य श्रीकांत नामधेयस्य लावण्य नामधेयस्य भारतम्म नामधेयस्य नागराज नामधेयस्य सकुटुंब सपरिवार पत्रस्य मनोहर कोडुकु पिल्लला जपु ज्योत्स्ना नामधेयस्य वैष्णवी नामधेयस्य सकुटुंब सपरिवार पत्रस्य अंतेना धर्मार्थकामोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं ఇంకా ఇక్కడ ఇసుకల్లో పోయి విషయ పెడితే చేంజ్ అయిపోతుంది ఇప్పుడు అందాం धर्मार्थकामोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं
गणपति नवरात्रोत्सव समये आदौ निर्विघ्नेन परिसमाप्यक्तं कलश गणाधिपति अद्याराधनमहंकरिषे రెండు గింజల చెంబుల వేయండి కొద్దిగా పసుపు వేయండి कलशे गंधाक्षित पुष्प धूप दीप नैवेद्यपेक्षः कलशस्य मुखे विष्णुं कंठे रुद्र समासितः समासितः मूले तत्र स्थितः ब्रह्मा मध्ये मातु विनाशः कुक्षं सागरे सर्वे सप्तदीपावसुन्दरः ऋग्वेदे यजुर्वेदो सामवेदो अधर्वणः लिङ्गेहितं सर्वे कलशान्त समासितः आत्र गायत्री सावित्री सरस्वती पुष्टिकार्यदा आयान्त कलश पूजार्थं दुर्दक्षयकारकः उपपुष्पवेणि दुर्दक्षयकारकः गंगे च यमुने चैव गोदावरी सरस्वती नर्मदा सिंधु कावेरी जलस्मिन् सन्निधं कुरु स्थिरो भव वर्गो भव संको भव सुप्रसन्न भव गणनात्वा गणपतिं हवामहे कविं कवीनामुपवस्त्रवस्त्रमं ज्येष्ठराजं ब्रह्मणस्पदानस्वनिर्णीतस्य साधनं श्रीमद्गणाधिपतये नमः गणपतिदेवताप्रीत्यर्थम् इति ध्यानपूर्वक नमस्कारां समर्पयामि तदङ्गत्वेन आदित्यादि नवग्रह देवताभ्यो नमः आसक्त्येन रहिता वर्तमाननिवेशन्नयेष मृतमर्तञ्च हिरण्येन सवितारथेन देवो याति भुवनानि पश्यन् अग्निं दूतं वृणीमहे होतारं विश्ववेदसम् अस्य यज्ञस्य सकृतं कद्रुद्राय प्रचेतसे मेदिष्टमायतसे वोचैम शन्तमगं हृदे आदिदेवता प्रत्यदेवता सहित सूर्यग्रह प्रसाद सिद्धिरस्तु नक्षत्र मध्य आगमिदवेయండి सूर्यग्रह प्रसाद सिद्धिरस्तु चंद्रग्रह प्रसाद सिद्ध्यर्थे चंद्रग्रहाराधने विनियोगः आप्याय समेत च विश्वत सोम विष्णुयं भव वाक्यस्य संगधे अप्सुमो सोम ब्रविदंतरिश्वानि भेषज अग्निंच विश्वशं भव गन्नि गणమయ్యదు రెండు గింజలే आप నేను జీవనది చేయ నువ్వు ఈ సంతం చేయకు आप्याय समेत च विश्वत सोम विष्णुयं भव वाक्यस्य संगधे अप्सुमो सोम ब्रविदंतरिश्वानि भेषज अग्निंच विश्वशं भव मापच्च विश्वभेषज गौरी निमायामि शलीलानि तक्षतेक प्रीतिपति सा चतपति अष्टापति नवपति बभुवसे सहस्राक्ष परमव्यमन आदेवता प्रत्यदेवता सहित चंद्रग्रह प्रसाद सिद्धिरसो मళ్ళీ రెండు గింజలు ఇక్కడే चंद्रग्रह प्रसाद सिद्धिरसो भागवर्धन यक्षंत రెండు గింజలే అగ్ని దౌర్తం దివాక ప్రతి ప్రతి మహాపాకం రేతా సిజన్వతి సో ఇక్కడనే నేను ఊహించిన కానీ అది చంద్రుడు నువ్వు ఎక్కడైతే ఇంకొక నేను మాత్రం చెప్పకముందే వేసినట్టయితే अरे अग्नि दौतम दिवाकर प्रति प्रति महापाकम रेता सिजन्वति सोना प्रतिभवनचार निवेशनी यच्चान शर्म सप्रदः क्षेत्र सपतिना वैकुं हितेन जयामसि गामश्वं पोषयित्वा सनामृति दिशः आदिदेवता प्रत्यदेवता सहित अंगार ग्रह प्रसाद सिद्धिरसो अక్కడ उद्भुतिसाग्ने प्रजाप्रियेण मिश्रपूर्तेकं सुजय दामयञ्चः पुनः प्रणुनगता धर्मयुनसिद्धहिन्तुवेदहम् इदं विष्णुचक्रमे त्रेदानि वेदपदं समुडमस्य पाकं सुरे जवताभिः सहस्रशेदिश पुरुषः सहस्राक्ष सहस्रपात सपुं विशतवृत्वा अत्यतिष्ठ दिशाङ्गुलम् आदिदेवता प्रत्यदेवता सहित बुधग्रह प्रसाद सिद्धिरस्सु आमूलक बुधग्रह प्रसाद सिद्धिरस्सु अदे बृहस्पति अतिधर्यो हरा कृतिमज्जनेषु यद्येव सप्त प्रजापता दभिनं ते चित्रम् इंद्रमरुत्व हिपाय सोमं वेद शार्वात अद्वसरस्सु तव प्रणीत तव शौर्यशर्मणा विवासन्तु कविसेज्ञः ब्रह्मज्ञानानां प्रथमं प्रस्तौति श्रीमति सुरेशवेनवः सबुज्ञा उपमा सरससप्तश्रवणे मतस्यवः आदेवता प्रत्यदेवता सहित बृहस्पति ग्रह प्रसाद सिद्धिरस्तु बृहस्पति ग्रह अनुग्रह प्रसाद सिद्धिरस्तु शुक्रान्ते अन्यज्जरन्ते अन्यदिशरूपे हनव देववासी विश्वा हिमाय सुदान भद्राति पूषन्निरात्रस्तः इंद्राणि मासनरास पद्मस्रम् अपरंजनाजरसामरदेवतिः अपरंजनाजरसामरदेवतिः ब्रह्मदेव इंद्राणि मासनरास पद्मस्रम् अपरंजनाजरसामरदेवतिः इंद्रं वो विश्वतस्वर्यावामहे जनेभ्यः अस्माकमस्तु केवलः आदेवता प्रत्यदेवता सहित शुक्रग्रह प्रसाद सिद्धिरस्तु शमग्निरग्निभिस्करचन्नस्तपसूर्यः संवातो वात्मरपसितः इमं यमः प्रस्तरमासीदाङ्गिरोपि पितृसंविधानः आत्ममन्त्रकविस्तावहन्तेन राजनविषामादेश्वः प्रजापतेन त्वदेतान्यन्यवंशजातानि परिता बभूव यत्कामस्ते जौमस्तनमस्तु वेदो श्यामपतियोरैनाम् आदेवता प्रत्यदेवता सहितः शनीश्वर याकं जनकदिक्कु शनीश्वर ग्रह प्रसाद सिद्धिरस्तु शनीश्वर ग्रह अनुग्रह प्रसाद सिद्धिरस्तु अनेककार कयान चित्र अभूत सदाभूत कया षष्ट्यवृतः अयं गौरुचिन्नक्रमीण सन्मातरं पुनः पितरं चक्रेन्तु स्वः नमोऽस्तु सर्पेभ्यो योगे च पृथिवीमनो यन्तरिक्षे दीपेभ्यो सर्पेभ्यो नमः आदिदेवता प्रत्यदेवता सहित राहु ग्रह प्रसाद सिद्धिरस्तु राहु ग्रह अनुग्रह प्रसाद सिद्धिरस्तु केतुं कृण्णकेतवे पेशमार्य आपेशेषं शक्तिर्जाजायतः सचितचितं चितेन्द्रमस्मै चित्तक्षत्रतं चन्द्रं वैं पुरुवीरं गृहन्तं चन्द्रचन्द्रार्गुणिदेव स्वः
ब्रह्मदेवानां परविकवीनां ऋषिविभागानां वैश्वमृगानां सेनाकुड्डनागं सतीनागं सोमः पवित्रमध्ये विरेभन् अद आदिदेवता भृत्यदेवता सहित केतुग्रह प्रसाद सिद्धिरस्तु केतुग्रह अनुग्रह प्रसाद सिद्धिरस्तु इंद्रमो विशद सर्यावमहे जनेभ्यः अस्माकमस्तु केवलः इंद्रलोकपालकमावाहयामि स्थापयामि पूजयामि अग्निदूतं ऋणीमहे वोतारं विशददेशम् अस्य यज्ञस्य सुकृतम् अग्निलोकपालकमावाहयामि स्थापयामि पूजयामि यमाय सोमगं सुमुता यमाय ज्योताभि यमगम यज्ञो गच्छद्दूतो अलङ्कृतः यमलोकपालकमावाहयामि स्थापयामि पूजयामि भूषणपरपरनैर्दुध्नावतीति सदिष्णतुस्य सह नैर्दुलोकपालकमावाहयामि स्थापयामि पूजयामि इममे वर्णासुति हवमध्या च मणया त्वामन्युराचके वरलोकपालकमावाहयामि स्थापयामि पूजयामि तव वायुतस्मचेतुर्मातरद्भुतः अवसरुणीमहे वायुलोकपालकमावाहयामि स्थापयामि पूजयामि सोमोदेनुकं सोमो अर्वन्तमाशिकं सोमो वीरं कर्मण्यं ददातुं पितृश्रवणं योगा तस्महे कुबेरलोकपालकमावाहयामि स्थापयामि पूजयामि तमीशानां जगतस्थं होमहेवयं भूषणो यदा वेदसामसदृते रक्षते पारिसप्तः ईशानलोकपालकमावाहयामि स्थापयामि पूजयामि सर पुष्प तथा नेटिకి నీళ్ళు చల్లండి పుష్ప అక్షతలు కాదు నీళ్ళు చల్లున్నాను చెంబులో నీళ్ళు పువ్వుతో తీసుకొని నెటికి చల్లండి ओम तच्चम योरारुणीमहे गातुं यज्ञाय यज्ञपतये देवी स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो स्तुतिपदे शं चतुष्पतः सहस्रशीर्ष पुरुषः सहस्राक्ष सहस्रपात् सभूमि विशतो वृत्वात् तिष्ठदशाङ्गुलं पुरुषये वेदकं सर्वं यद्भूतं यच्च भव्यम् उतामृतस्य शेषाण यदन्ये नातिरोहतिः एतावानस्य महिमा आदौ जायगच्छ पुरुषः पादस्य विश्वभूतानि त्रिपादस्य मृतं दिभिः अदा नवग्रह देवताप्रीत्यर्थम् अष्टदिक्पालदेवताप्रीत्यर्थं पशु गवेण्डि गन्धद्वारां दुरादर्शां नित्यपुष्टां गणेशनम् ईश्वरीकं सर्वभूतानां तामिकोपक्वये श्रियं गन्धं धारयामि ऐरिवभोगे पर्येतिं बाहुल्याय परिपादमानः असज्ञो विषमनानि पुमान्मागुं पुंपरिपातु विश्वतः सुगन्धपरिमलद्रव्याणि समर्पयामि समस्त सौभाग्य द्रव्याणि समर्पयामि पूल పెట్టండి ఇప్పుడు ओम सूर्याय नमः ओम चंद्राय नमः ओम अग्नये नमः ओम चंद्राय नमः ओम अंगारकाय नमः ओम बुधाय नमः ओम बृहस्पतये नमः ओम शुक्राय नमः ओम शनेश्वराय नमः ओम राहवे नमः ओम केतवे नमः निधि ओम केतवे नमः ఇది నవగ్రహ దేవతాభ్యో నమః నవగ్రహ దేవతాభ్యర్థం అష్టదిక్పాల దేవతాభ్యర్థం పుష్పై పూజయామి पुष्पै पूजयामि वनस्पतिर्भवेदिव्येन गन्धेषुसन्तं आग्नेयं सर्वदेवानां धूपोऽयं प्रतिवेदं धूपमाग्रापयामि साध्यं सम्यक्तं वैना योजितं प्रिया गृहणामङ्गलं दीपं त्रैलोक्यं दिव्रापः भक्त्यादीपं प्रयच्छामि देवाय परमात्मने జ్యోతి నమోస్తుతే మంగళ నీరాజనం సందర్శయామి ఒకటి పండుగ కొద్దిగా అదా సంభాపన నివేద్యం నివేదయామి ఓం భోర్వోసః తత్సర్వతివరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్ ओम प्राणाय स्वाहा अपनाय स्वाहा उदनाय स्वाहा ब्रह्मणे स्वाहा मध्य मध्ये पाणिं समर्पयामि पूर्वपश्चिम समर्पयामि उत्तरपश्चिम समर्पयामि हस्तं प्रक्षालयामि पादं प्रक्षालयामि मुखं प्रक्षालयामि अमृतमस्तु अमृतो पिदानमसिः उत्तरे शुभकर्मण्य विघ्नमस्तिः इति भवन्तो भ्रमन्तो अने ध्यानवना षोडशोपचार पूजया च भगवान् सर्वात्मक सुकृत वरदो भूत्वा अदा नवग्रह प्रसादेन यजमानस्य शिरसा गृह्णामि नमस्करोमि కొద్దిగా పసుపు చేతులు వేసుకొని గౌరవం చేసి అక్కడ పెట్టండి లోపల ఇంకెంత రాంగా అంటే తీసుకొచ్చేట మా ప్లేట్లో ఉంది ప్లేట్లు ఉంది కదా ప్లేట్లు ఉండేది కానీ అక్కడ ఉన్నది కొన్ని వాటర్ ఎక్కడ చెంబులో ఉంది ముట్టించి పెట్టి
కింద ఒకటి స్టీల్ ఇస్తారు చిన్న గిన్నె వెనక కుడకల పెట్టి गौरी देवताभ्य नमः गौरी विमायामि शरीराणि तक्षते गवृदि द्विपदी अगगन తీసుకో द्विपदी साचतपदी अष्टापदी नवपदी बभूवसी सहस्राक्ष परमेव्यमन् गौरी पद्मशशि मेधा सावित्री विषयजय देवसेना स्वकासः मातरु लोकमातर धृति पुष्टिदा पुष्ट्यात्मनः कुलदेवता ब्राह्मणे मैसरि चैव कौमारी वैष्णवदा वाराहि चैव चान्द्राणि चामुण्डी गौरी देवता प्रीत्यर्थं पुष्पैः पूजयामि ओं गौर्यै नमः ओं शशये नमः ओं मेधाय नमः ओं देवसेनाय नमः ओं सदाय नमः ओं मातराय नमः ओं लोकमातराय नमः गौरी देवता प्रीत्यर्थं इति आत्मत्रय नमस्कारां समर्पयामि तदंगत्वेन प्रधान कलश देवताभ्यो नमः రెండు అక్షరాలు తీసుకున్న కలశం మీద వేయండి నేను గుడ్డ చుట్టు పెట్టాను కొబ్బరికాయ మీద ఆ కలశేషి దాపి దీపవిత్రే పరిషజ్యతే ఉగ్రే రాజ్ఞే శేషం వర్ధతే ఆపో వా ఇదం సర్వం విషభూతన్యాపః ప్రాణామాప మృతామాప స్వరాప విరాప పచ్చదాగుషాప జ్యోతిగుంజాప యశుంజాప సర్వదేవతాం భూర్భోస్సరాపో కలశే వనదేవతా ప్రీత్యర్థం ఆత్మత్రయ నమస్కారాం సమర్పయామి తదంగత్వేన మహాగణాధిపతి దేవతాభ్యో నమః गणानात्वा गणपतिगुं अवामहे कविं कवीनाउपवस्त्रवस्त्रमं ज्येष्ठराजं ब्रह्मणस्पद आमस्वन्नेकतिस्येदानं श्रीमहागणाधिपतये नमः गणाधिपत्यर्थं शुद्धोदकस्नानं तमवाक्योत् नीलगणपति देवन्ति ओम भद्रं कर्णेभिः छेदनादु आत्तोर्जल ओम भद्रं कर्णेभिः शृणुयामदेव भद्रं पश्येम क्षरभजत्र स्थिरे रङ्गेति सुवाससनोभिः यसेमदेवाहितमेदायुः स्वस्ति न इंद्रो बुद्धसर्वः स्वस्ति न भूषो विश्ववेदः स्वस्ति न काशो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्ददातुः गणाधिपति देवता प्रीत्यर्थं शुद्धोदकस्नानं समर्पयामि स्नानान्तरं शुद्धाचमनीयं समर्पयामि अदा स्नानान्तरं पञ्चामृतम् आप्याय समेतते विशतसोमवृष्ण्यं भवभाग्यस्य सङ्गते क्षीरेण स्नापयामि दधिग्रावन्नो अकारिशं जिष्णोकस्विश्य वाजिनः सुरभिनो मुकारतत्पनाय वंशितारसित इति दधिना स्नापयामि शुक्रमसि ज्योतिरसि तेजोसि देवो वस्ववितोत्पन्नावत्सित्रेण पवित्रेण वससूर्येष्वलक्ष्मीभिः आज्येन स्नापयामि मधुवातारुतायते मादुच्छरन्ति सिन्धोः माद्वीनन्तौषधिः मधुसक्तमुदौषधिः मधुमापितं रसः मधुगौरस्त्रपितः मधुमानो वनस्पतिर्मधुभागमस्तु सूर्यः इति मधुना स्नापयामि स्वादुपवस्य दिव्याय जन्मने स्वादरिन्द्राय सहवैतुनाम्ने स्वादर्मित्राय वर्णाय वायवे बृहस्पति प्रस्थानो मुञ्चतो सः श्रीशर्करेण स्नापयामि यापलनिर्यापलपुष्पा पुष्पयाच्च पुष्पिणी बृहस्पति प्रस्थानो मुञ्चतो सः विफलोदिकेन स्नापयामि गणाधिपतिदेवताप्रीत्यर्थं शुद्धोदकस्नानम् आपोष्टमयभुवास्थानभुज्य ददातनः मैरनय चक्षुषे यो वश्वतमोरसस्य भाजेदेन उषतिरवातरः तस्मातरङ्गमावो यस्य क्षयाय जन्मदः आपो जनयदाचनः गणाधिपतिदेवताप्रीत्यर्थं वस्त्रयुग्मं धारयामि